नमो भगवते रुद्राय नमस्ते रुद्रमन्यममुतो दह्यते नमः नमस्ते अस्तुधन्वने बाहुभ्यामुदते नमः यातगिरुः शिवतमा शिवं बभूवते धनुः शिवाशरौजायातपतजानो रुद्रमृडजा याते रुद्रशिवा तनूरघोरापापकाशिनी यजानस्तनुभाषन्तमजादिविशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रताङ्कुरुमाहि पुंसेः पुरुषम् जगत् शिवेन वचसाद्वाजिरिषाच्छा वदामसि यथा नः सर्वविद्जगदयक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो दीप्योऽभिषक् अहेकश्च सर्वास्ताम्रो अर्णमुतबभ्रुस्सु मङ्गलः ये चैवागुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखम् हेम धीमहे असौजो वसन्पतिनीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नदः रजः उतैनम् विश्वा भूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवमुतो दैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यातगिषुः शिवतमा शिवम् बभूवते धनुः शिवाशरव्याजातपतजानो रुद्रमृडजा याते रुद्रशिवा तनूरघोरापापकाशिनी यजानस्तनुभाषन्तमजाजिरिशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रताङ्कुरुमाहि पुंसेः पुरुषम् जगत् शिवेन वचसा त्वाजिरिषाच्छा वदामसि यथा नः सर्वविद्जगदयक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहेकश्च सर्वान् जम्भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुस्सु मङ्गलः ये चैमागुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखम् खेडधीमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदः रजः उतैनम् विश्वा भूतानि सदृष्टे उभाभ्यामुदते नमो बाहुभ्यान्तपधन्वने परिते धन्वनो हेतिरस्मान् मृणक्तु विश्वतः अथो जयिषुधिस्तभारे अस्मन्निधेहितम् नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय कृषीमते पथीनाम् पतये नमो नमो बभ्रुषाय व्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीगिने पुष्टानाम् पतये नमो नमो भवस्य हेत्यै जगताम् पतये नमो नमो रुद्राजातताविने क्षेत्राणाम् पतये नमो नमः सूतायाहन्त्याय वनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रणे वानिजाय कक्षाणाम् पतये नमो नमो भवन्तये वारिवस्कृताय उषधीनाम् पतये नमो नमो उच्चैर्घोषाणाम् क्रन्दयते भक्तीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय व्याधिनः व्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिने स्तेनानाम् पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमः सृगाभिभ्यो जिघाकुम् सद्भ्योमुष्णताम् पतये नमो नमो शिवभ्यो नत्पञ्चरभ्यः प्रकृन्तानाम् पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नमः इषुमद्भ्यो धन्वाभिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आजत्सद्भ्यो विशतभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शनानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमः मुकनाभ्यस्त्रगुंहतीभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो
गणेभ्यो गणपतिभ्यस्तमो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तमो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तमो नमो नमो रथिभ्यो रथेभ्यस्तमो नमो नमो रथेभ्यो रथपतिभ्यस्तमो नमो नमः सेनाभ्यः सेनानिभ्यस्तमो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यस्तमो नमो नमः दक्षभ्यो रथकारेभ्यस्तमो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यस्तमो नमो नमः कृषकृभ्यो धर्मकृभ्यस्तमो नमो नमो मृगजभ्यश्च नमो नमः श्रभ्यश्रपतिभ्यस्तमो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो दिशाय च शिपिविष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवे च अधिराय च नमः शीघ्रिजाय च शीघ्राय च नमो ऊर्ण्याय च वस्वन्याय च नमः स्नोदस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमो पूर्वजाय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च श्रुताय च नमः शूराय च अभिन्दते च नमो वर्मणे च मनोक्षिणे च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुभ्याय च हन्याय च नमो धन्नवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च सुधिपते च नमस्ते क्षीणवे च युधने च नमस्नायुधाय च सुधन्वने च नमः स्तुत्याय च अध्याय च नमः काव्याय च नीत्याय च नमः सूत्याय च सहस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः जीध्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च